कुन्ती उवाच। नमस्ये नमस्ये पुरुषं पुरुषं त्वा त्वा आद्यम् आद्यम् ईश्वरम् ईश्वरं प्रकृतेः प्रकृतेः परम् परम् अलक्ष्यं अलक्ष्यं सर्वभूतानाम् सर्वभूतानाम् अन्तः अन्तः बहिः बहिः अवस्थितम्। अवस्थितम्। नमस्ये पुरुषं त्वाद्यम् नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम्। ఈశ్వరం ప్రకృతే परम् अलक्ष्यं सर्वभूतानाम् अलक्ष्यं సర్వభూతానాం अन्तर्बहिरवस्थितम्। అంతర్బహిరవస్థితం नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम्। నమస్తే పురుషం ఈశ్వరం ప్రకృతే పరం अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। అలక్ష్యం సర్వభూతానాం అంతర్బహిరవస్థితం। नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम्। अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। నమస్తే పురుషం ఈశ్వరం పరం అలక్ష్యం సర్వభూతానాం అంతర్బహిరవస్థితం। Srimati Kunti said, O Krishna, I offer my obeisances unto you because you are the original personality and are unaffected by the qualities of the material world. You are existing both within and without everything, and yet you are invisible to all. कुन्त्युवाच। ఉవాచ नमस्ये पुरुषं त्वाद्यम् నమస్తే పురుషం नमस्ये पुरुषं त्वाद्यम् నమస్తే పురుషం ఆద్యం ईश्वरं प्रकृते परम्। ఈశ్వరం ప్రకృతే పరం ईश्वरं प्रकृते परम्। ఈశ్వరం ప్రకృతే పరం अलक्ष्यं सर्वभूतानाम् అలక్ష్యం సర్వభూతానాం अलक्ष्यं सर्वभूतानाम् అలక్ష్యం సర్వభూతానాం अन्तर्बहिरवस्थितम्। అంతర్బహిరవస్థితం अन्तर्बहिरवस्थितम्। అంతర్బహిరవస్థితం। नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम्। నమస్తే పురుషం త్వాద్యం ఈశ్వరం ప్రకృతే नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम्। నమస్తే పురుషం త్వాద్యం ఈశ్వరం ప్రకృతే పరం अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। पूरा श्लोक। नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। नमस्ते पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। नमस्ते पुरुषं त्वाद्यम् अन्तर्बहिरवस्थितम्। Verse number 19. Maya Maya Javanika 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 आच्छन्नम् आत्मं अज्ञा अज्ञा अधोक्षजम् अधोक्षजम् अव्ययम् अव्ययम् न लक्ष्यसे न लक्ष्यसे मूढदृशा मूढदृशा नटः नटः नाट्यधरः नाट्यधरः यथा यथा माया जवनिकाच्छन्नम् माया जवनिकाच्छन्नम् अज्ञाधोक्षजम् अव्ययम् अज्ञाधोक्षजम् अव्ययम् न लक्ष्यसे मूढदृशा न लक्ष्यसे नटो नाट्यधरो यथा। नटो नाट्यधरो यथा माया जवनिकाच्छन्नम् अज्ञाधोक्षजम् अव्ययम् माया जवनिकाच्छन्नम् जवनिकाच्छन्नम् अधोक्षजम् अव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा। न लक्ष्यसे नाट्यधरो यथा। पूरा श्लोक। माया जवनिकाच्छन्नम् अज्ञादोक्षजम् अव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा। माया जवनिकाच्छन्नम् अधोक्षजम् लक्ष्यसे यथा। Translation. Being beyond the range of limited person's perception, you are the eternally irreproachable factor covered by the curtain of deluded energy. You are invisible to the foolish observer, exactly as an actor dressed as a player is not recognized. మాయా జవనికాచ్ఛన్నం మాయాజవనికాఛన్నం మాయా జవనికాచ్ఛన్నం మాయాజవనికాఛన్నం అజ్ఞాధోక్షజం అవ్యయం అజ్ఞాదోక్షజం అజ్ఞాధోక్షజం అవ్యయం అజ్ఞాదోక్షజం అవ్యయం న లక్ష్యసే మూఢదృశా న లక్ష్యసే మూఢదృశా నాలక్ష్యసే మూఢదృశా నటో నాట్యధరో యథా నటో నటో యథా నటో నాట్యధరో యథా నటో నాట్యధరో యథా మాయా జవనికాచ్ఛన్నం అజ్ఞాధోక్షజం అవ్యయం కాఛన్నం అజ్ఞాదోక్షజం అవ్యయం మాయా జవనికాచ్ఛన్నం అజ్ఞాధోక్షజం అవ్యయం మాయాజవనికాఛన్నం అజ్ఞాదోక్షజం అవ్యయం న లక్ష్యసే మూఢదృశా నటో నాట్యధరో యతా నటో నాట్యధరో యథా న లక్ష్యసే మూఢదృశా నటో నాట్యధరో యథా నాలక్ష్యసే మూఢదృశా నటో నాట్యధరో యథా पूरा श्लोक माया जवनिकाच्छन्नम् अज्ञाधोक्षजम् अव्ययम् न लक्ष्यते मूढा नटो नाट्यधरो यथा అదోక్షజం అవ్యయం నలక్ష్యసే మూఢదృశా నటో నాట్యధరో माया जवनिकाच्छन्नम् अज्ञाधोक्षजम् अव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा మాయాజవనికాఛన్నం అజ్ఞాదోక్షజం నాట్యధరో యథా Verse number 20. तथा తథా परमहंसानां పరమహంసానాం मुनीनां మునీనాం अमल आत्मनां ఆత్మనాం भक्तियोग భక్తియోగ विधान अर्थं విధానార్థం कथं కథం पश्येम పశ్యేమ हि स्त्रियः। यः तथा परमहंसानां तथा परमहंसानां मुनीनाम् अमलात्मनाम् अमलात्मनां भक्तियोगविधानार्थं भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः। कथं पश्येमहि प्रियाः। तथा परमहंसानां मुनीनाम् अमलात्मनाम् तथा परमहंसानां अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः। भक्तियोगविधानार्थं पश्येमहि प्रियाः। तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं तथा परमहंसानां अमलात्मनां विधानार्थं योगविधानार्थं पश्येमहि प्रियाः। Translation: You yourself descend to propagate the transcendental science of devotional service unto the hearts of the advanced transcendentalists and mental speculators. You are purified by being able to discriminate between matter and spirit. How then can we women know you perfectly? तथा परमहंसानां तथा परमहंसानां तथा परमहंसानां तथा परमहंसानां मुनीनाम् अमलात्मनां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं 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 कथं पश्येमहि स्त्रियः। कथं पश्येमहि कथं पश्येमहि स्त्रियः। कथं पश्येमहि प्रियाः। तथा परमहंसानां मुनीनाम् अमलात्मनां तथा परमहंसानां तथा परमहंसानां मुनीनाम् अमलात्मनां तथा भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः। भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः। भक्तियोगविधानार्थं कथं पश्येमहि पूरा श्लोक। तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः। तथा तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः। तथा योगविधानार्थं पश्येमहि। Next. This is in our daily verse, so we'll chant once with the meaning. Krishnaya Vasudevaya कृष्णाय वासुदेवाय Devaki Nandanaya cha देवकीनन्दनाय च Nanda Gopakumaraya नन्दगोपकुमाराय Govindaya Namo Namaha. गोविन्दाय गोविन्दाय नमो नमः। Let me therefore offer my respectful obeisance unto the Lord, who has become the son of Vasudeva, the pleasure of Devaki, the boy of Nanda, and the other cowherd men of Vrindavana, and the enlivener of the cows and the senses. Krishnaya Vasudevaya कृष्णाय वासुदेवाय Devaki Nandanaya cha देवकीनन्दनाय Nanda Gopakumaraya नन्दगोपकुमाराय Govindaya Namo Namaha. गोविन्दाय गोविन्दाय नमो नमः। Krishnaya Vasudevaya Devaki Nandanaya cha कृष्णाय कृष्णाय वासुदेवाय देवकीनन्दनाय च Nanda Gopakumaraya Govindaya Namo Namaha. नन्दगोपकुमाराय गोविन्दाय नमो नमः। Krishnaya Vasudevaya Devaki Nandanaya cha Nanda Gopakumaraya Govindaya Namo Namaha. कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय Next verse, verse number 22. Namaha नमः Pankajanabhaya पङ्कजनाभाय Namaha नमः नमः Pankajamaline पङ्कजमालिने Namaha नमः Pankajanetraya पङ्कजनेत्राय Namaha te नमः ते Pankaja Angraye. Pankaja Angraye. Nama Pankaja Nabhaya. Nama Pankajanabhaya. Nama Pankaja Maline. Nama Pankajamaline. Nama Pankaja Netraya. Nama Pankajanetraya. Namaste Pankajangraye. Namaste Pankajangraye. Nama Pankajanabhaya. Nama Pankajamaline. Nama Pankajanabhaya. Pankajamalini. Nama Pankajanetraya. Namaste Pankajangraye. Namo Pankajanetraya. Namaste Pankajangraye. Nama Pankajanabhaya. Nama Pankajamaline. Nama Pankajanetraya. Namaste Pankajangraye. Nama Pankajanabhaya. Pankajamaline. Pankajanetraya. Pankajangraye. Pankajangraye. My respectful obeisance are unto you, O Lord, whose abdomen is marked with a depression like a lotus flower, who are always decorated with garlands of lotus flowers, whose glance is as cool as the lotus, and whose feet are engraved with the lotuses. Nama Nama Pankajanabhaya. Nama Pankajanabhaya. Nama Pankajanabhaya. Nama Pankajanabhaya. Nama Pankajanabhaya. Pankajamalini. Prabhuji, we can't hear you.